श्री दत्तात्रेयस्तोत्रम् जटाधरम् पाण्डुरङ्गम् शूलहस्तम् कृपानिधिम् सर्वरोगहरम् देवम् दत्तात्रेयमहम् भजे अस्य श्री स्तोत्रमन्त्रस्य भगवान् नारदर्षिः अनुष्टुप्छन्दः श्रीदत्तः परमात्मा देवता श्रीदत्तप्रीत्यर्थे जपे विनियोगः नारद उवाच जगदुत्पत्तिकर्त्रे च स्थितिसंहारहेतवे भवपाशविमुक्ताय दत्तात्रेय नमोऽस्तु ते जराजन्मविनाशाय देहशुद्धिकराय च दिगम्बरा दयामूर्ते दत्तात्रेय नमोस्तु ते कर्पूरकान्तिदेहाय ब्रह्ममूर्तिधराय च वेदशास्त्रपरिज्ञाय दत्तात्रेय नमोस्तु ते कृशस्थूल नाम गोत्र विवर्जित पञ्चभूतैकदीताय दत्तात्रेय नमोऽस्तु ते यज्ञभोक्त्रे च यज्ञाय यज्ञरूपधराय च यज्ञप्रियाय सिद्धाय दत्तात्रेय नमोऽस्तु ते आदौ ब्रह्मा हरिर्मध्ये ह्यन्ते देवः सदाशिवः मूर्तित्रयस्वरूपाय दत्तात्रेय नमोऽस्तु ते भोगालयाय भोगाय योगयोग्याय धारिणे जितेन्द्रिया जितज्ञाय दत्तात्रेय नमोऽस्तु ते दिगम्बराय दिव्याय दिव्यरूपाधराय च सदोदित परब्रह्म दत्तात्रेय नमोऽस्तु ते जम्बूद्वीपे महाक्षेत्रे मातापुरनिवासिने जयमाना सतां देव दत्तात्रेय नमोऽस्तु ते भिक्षाटनं गृहे ग्रामे पात्रं हेममयं करे नाना स्वादमयी भिक्षा दत्तात्रेय नमोऽस्तु ते ब्रह्मज्ञानमयी मुद्रा वस्त्रे चाकाशभूतले प्रज्ञानघनबोधाय दत्तात्रीय नमोस्तु ते अवधूता सदानन्द परब्रह्मस्वरूपिणी विदेहदेहरूपाय दत्तात्रीय नमोऽस्तु ते सत्यरूपा सदाचार सत्यधर्मापरायण सत्याश्रय सत्या परोक्षाय दत्तात्रेय नमोस्तु ते शूलहस्ता गदापाणि वनमाला सुकन्धरा यज्ञसूत्रधरा ब्रह्मन् दत्तात्रेय नमोऽस्तु ते क्षराक्षरस्वरूपाय परात्परतराय च दत्तमुक्तिपरस्तोत्र दत्तात्रेय नमोऽस्तु ते दत्त दत्तस्वात्मा स्वरूपिणी गुणनिर्गुणरूपाय दत्तात्रेय नमोऽस्तु ते शत्रुनाशकरम् स्तोत्रम् ज्ञानविज्ञानदायकम् सर्वपापम् क्षमम् याति दत्तात्रेय नमोऽस्तु ते इदं स्तोत्रं महादिव्यं दत्तप्रत्यक्षकारकम् दत्त प्रसादाच्च नारदेन प्रकीर्तितम् इति श्रीनारदपुराणे नारदविरचितम् श्रीदत्तात्रेयस्तोत्रम्